मम उपात्त समस्त दुर्तेक्षाधार श्री परमेश्वरम श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामशिवासरे द्विकोटि द्वादश ज्योतिर्लिङ्गालय शिवपञ्चायतना सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्य चन्दकुल गोत्रोद्भवस्य रमेश नामधेयस्य धर्मपत्नीं सन्ध्याराणि नाम्नीं सह कुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्तेक्षाधार श्री परमेश्वरम श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामशिवासरे द्विकोटि द्वादश ज्योतिर्लिङ्गालय शिवपञ्चायतना सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्य विदुषि गोत्रोद्भवस्य राजुनामधेयस्य धर्मपत्नी राधानाम्नीं सह कुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्तेक्षाधार श्री परमेश्वरम श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामशिवासरे द्विकोटि द्वादश ज्योतिर्लिङ्गालय शिवपञ्चायतना सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्य गोशेष गोत्रोद्भवस्य वेङ्कटरमण नामधेयस्य धर्मपत्नीं उमामहेश्वरी नाम्नीं सह कुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्देक्षाधार श्री परमेश्वरम उद्देश्य श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामस्य दिकोटि द्वादश ज्योतिर्लिंगालय शिवपञ्चायतना सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्यां मिथुनकुलगोत्रोद्भवस्य सुरेशनामधेयस्य धर्मपत्नीं प्रमिलनाम्नीं सहकुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्देक्षाधार श्री परमेश्वरम उद्देश्य श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामस्य वासरे दिकोटि द्वादश ज्योतिर्लिंगालय शिवपञ्चायतना सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्यां मिथुनकुलगोत्रोद्भवस्य विश्वानन्दनामधेयस्य धर्मपत्नीं सरलनाम्नीं सहकुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्देक्षाधार श्री परमेश्वरम उद्देश्य श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामस्य वासरे दिकोटि द्वादश ज्योतिर्लिंगालय शिवपञ्चायतना सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्यां पैडिपालगोत्रोद्भवस्य आदिनारायणनामधेयस्य धर्मपत्नीं पद्मजानाम्नीं सहकुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्तेक्षाधारा श्री परमेश्वरम श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्यां आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे वर्तवर्षे वर्तखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामशिवासरे द्विकोटि द्वादश ज्योतिर्लिंगालय शिवपञ्चायतन सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्यां पैडिपालगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्नीम् उमानाम्नीं सह कुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्तेक्षाधारा श्री परमेश्वरम श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्यां आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे वर्तवर्षे वर्तखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामशिवासरे द्विकोटि द्वादश ज्योतिर्लिंगालय शिवपञ्चायतन सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्यां श्रीलकुलगोत्रोद्भवस्य वेङ्कटेशं नामधेयस्य धर्मपत्नीं शशिकलनाम्नीं सह कुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये। मम उपात्त समस्त दुर्तेक्षाधारा श्री परमेश्वरम श्री परमेश्वर प्रीत्यर्थं शुभे शुभे मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्यां आद्य ब्राह्मणा द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे वर्तवर्षे वर्तखण्डे मेरु दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे बुग्गारं ग्रामशिवासरे द्विकोटि द्वादश ज्योतिर्लिंगालय शिवपञ्चायतन सन्निधौ चान्द्रमानेन अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री विश्ववासनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे एकादशी तिथौ स्थिरवासरे शुभयोगे शुभकरुणे एवं गुणविशेष विशिष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्यां एलिसेल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य धर्मपत्नीं पद्मनाम्नीं सह कुटुम्बानां क्षेम स्थैर्य धैर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थं कार्तिकमासे अभिषेकं पूजं करिष्ये।